भृगभृगुमुनिमोहिन्यम्बरीषादिवृत्तेष्वयि तव किमहत्त्वं सर्वशर्वादिजैत्रम् स्थितमिह परमात्मन् निष्कलार्वागभिन्नं किमपि यदवभातं तद्धि रूपं तवैव मूर्तित्रयेश्वर सदाशिव पञ्चगं यत् प्राहुः परात्मवपुरेश सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहुर्धाधातु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकार चेष्टादिकं च तव शङ्करनाम्नि मूर्तौ तं च त्रिमूर्त्यधिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः शंसन्त्युपासनविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम् श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्ठमेव स हि नाम सहस्रकादिव्याख्याद्भवस्तुतिपरश्च गतिं गतोऽन्दे मूर्तित्रयादिगमुवाच च मन्त्रशास्त्रस्यादौ कलाय सुषमं सकलेश्वरं त्वाम् ध्यानं च निष्कळमसौ प्रणवे खलुक्त्वा त्वामेव तत्र सकलं निजगादनान्यम् समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपदत्रिभागतः परं पदं ते कथितं न शूलिनः यद्ब्राह्मकल्पैः भागवतद्वितीयस्कन्धोदितं वपुरनावृतमीशधात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधवः शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवानधिकारिहेतोस्कान्दादिकेषु तव हानिवजोऽर्थवादैः भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेधार्थवादगदयः खलु रोचनार्थाः स्कान्दादिकेषु बहवोऽत्र विरुद्धवादास्त्वत्तामसत्त्वपरिभूत्युपशिक्षणाद्याः यत्किञ्चिदप्यविदुषापि विभो मयोक्तं तन्मन्त्रशास्त्रवचनाद्यभिदृष्टमेव व्यासोक्तिसारमयभागवतोपगीत क्लेशान् विधूय कुरु भक्तिभरं परात्मन् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।